श्रीगणेशाय नमः। हरि ओं। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलम्। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यमूतामृततु शिष्याणो यदन्नेनातिरोहति। एतावाणस्य महिमातो जायांश्च पुरुषः पादस्य विश्वभूतानि त्रैपादस्यामृतं दिवि। त्रैपादुर्ध्वमुदित्पुरुषः पादस्येहा भवत्पुनः ततो विश्वं व्यक्रामत शासनानशने अभि। तस्माद्विराजायत विराजो आदिपुरुषः सदातो अत्यर्च्यत पश्चात् भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासिदाज्यं ग्रीष्म इद्मश्शरद्धविः। तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयुज्यन्त साध्या ऋषयश्च ये। तस्माद् ज्ञात सर्वभूतसंभृतं पृषदाज्यं पशुन्दाश्चक्रे वायव्यान्नारण्यान् ग्राम्याश्च ये। तस्माद् ज्ञात सर्वभूतरजसामाणि तद्निरे छन्दांसि तद्निरे तस्माद्यजुस्तस्मात् जायत। तस्मादश्वा अजायन्त ये केशो भयादतः गावोः तद्निरे तस्माज्जाता अजावयः। यत्पुरुषं व्यदधो कथिता विकल्पेन मुखं किमस्य कौ बाहु कौरुपादा उच्यते। ब्राह्मणोऽस्य मुखमासीद बाहुराजन्यकृतः उरुदतस्य यद्वैश्यपदभ्यां शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत। मुखान्निन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्यासीदन्तरिक्षं शेष्णो देव संवर्तत। पदभ्यां भूमिर्देश श्रोत्रात् तथा लोका अकल्पयन्। सप्तसनपरितै श्रीसप्तसमितकृताः देवा यद्यज्ञं तत्त्वाना अबध्नन् पुरुषं पशुं। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। तेहनाकं महिमान् सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। हरि ओम्। अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधानि ददे पदं समूढहंसि पांसुरे। त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः तो धर्माणि धारयन्। विष्णो कर्माणि पश्यति तो व्रतानि पस्पसेन्द्रस्य युज्यसुखा। तद्विष्णो परमं पदं सदा पश्यन्ति सुरैर्दिव्यचक्षुरा ततं। तद्विप्रासो विपण्यवो जागृवान् समिन्धते विष्णुर्यत्परमं पदम्। ॐ देवस्य त्वा सवितो प्रसवेष्टिनर्बाहुभ्याम् उष्णो हस्ताभ्याः अग्नेस्तेजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेण विषिञ्चाभि बलाय श्रियै यशसेनाद्याय। ॐ भूर्भुवस्वः अमृताभिषेकोऽस्तु शान्ति पुष्टिस्तुष्टिश्चास्तु। ॐ शान्ति शान्ति शान्तिः।